अथ प्रथमाष्टके चतुर्थप्रश्नः प्रारम्भः। ॐ उभये वा एते प्रजापतेरध्यसृज्यन्त देवाश्चासुराश्च तान्न व्यजानात् इमेऽन्य इति स देवानगुंशूनकरोत् तानभ्यशृणोत् तान् पवित्रेणापुनात् तान् परस्तात् पवित्रस्य व्यगृह्णात् ते ग्रहा अभवन् तद्ग्रहाणाङ्ग्रहत्वम् देवता वा एता गजपानस्य गृहे गृह्यन्ते यद्ग्रहाः विदुरेणं देवाः यस्यैवं विदुष एते ग्रहा गृह्यन्ते एषा वै सोमस्याहुतिः यदुपागुंशुः सोमेन देवागस्तर्पयानीति खलु वै सोमेन गजते यदुपागुंशुञ्जुहोति सोमेनैव तद्देवागस्तर्पयति यद्ग्रहान् जुहोति देवा एव तद्देवान् गच्छन्ति यच्चपसान् जुहोति तेनैवानुरूपेण गजपानः सुवर्गं लोकमेति किन्वे तदग्र आसीदित्याहुः यत्पात्राणीति इयं वा एतदग्र आसीत् मृण्मगानि वा एतान्यासन् तैर्देवानव्यावृतमगच्छन् तगेतानि दारुमगानि पात्राण्यपश्यन् तान्यकुर्वत तैर्वैते व्यावृतमगच्छन् यद्दारुमगानि पात्राणि भवन्ति व्यावृतमेव तैर्यजमानो गच्छति यानि दारुमगानि पात्राणि भवन्ति अमुमेव तैर्लोकमभिजगति यानि मृण्मगानि इममेव तैर्लोकमभिजगति ब्रह्मवादिनो वदन्ति काश्चतस्रस्थालीर्वायव्याः सोमग्रहणीरिति देवा वै पृष्णिपदुःक्रन् तस्या एते स्तना आसन् इयं वै पृष्णिः तावादित्या आदित्यस्थाल्या चतुष्पदः पशूनदुःक्रन् यदादित्यस्थाली भवति चतुष्पद एव तया पशूनि गजपान इमां दुहे तामिन्द्र उक्थ्यस्थाल्येन्द्रियमदुहत् यदुक्थ्यस्थाली भवति इन्द्रियमेव तया गजपान इमां दुहे तां विश्वे देवा आग्रगणस्थाल्योर्जपदुःक्रन् यदा आग्रगणस्थाली भवति ऊर्जमेव तया गजपान इमां दुहे तां मनुष्या ध्रुवस्थाल्याजिरदुःक्रन् यद्ध्रुवस्थाली भवति आयुरेव तया गजपान इमां दुहे स्थाल्या गृह्णाति वायव्येन जुहोति तस्मादन्येन पात्रेण पशून् दुहन्ति अन्येन प्रतिगृह्णन्ति अथो व्यावृतमेव तद्यजमानो गच्छति युवगुं सुराममश्विना नमुचा वासुरे स च पिपिपाटा शुभस्पति इन्द्रं कर्म स्वावतं पुत्रमिव पितरा वश्विनोभा इन्द्रावतं कर्मणातगुं सदाभिः यत्सुरावं व्यपिपश्यचीभिः सरस्वती त्वामघवन्नभीष्णात् अहाव्यग्ने हविरास्येते सृचैव घृतं चमू इव सोमः वाचसनिकुं व्रगिमस्मे सुवीरं प्रशस्तं धेहि यशसं बृहन्तं यस्मिन्नश्वासऋषभास उक्षणः वशामेषा अवसृष्टा स आहुताः कीलालपे सोमपृष्ठाय वेधसे हृदा मतिञ्जनगचारुभग्नये नानाहिवान् देवहितगुं सदोमितं मासकुं सृक्षाथां परमे व्योमन् सुरा त्वमसि शुष्मिनी सोम एषः मामाहिगुंसि स्वाञ्योनिमाविशन् यतत्र शिष्टगुं रसिनः सुतस्य यदिन्द्रो अपि भच्छचीभिः अहं तदस्य मनसा शिवेन सोमगुं राजानमिह भक्ष्यामि द्वे श्रुति अशृणवं पितॄणाम् अहं देवानामुतमर्त्यानां ताभ्यामिदं विश्वं भुवनगुं समेति अन्तरा पूर्वमपरं च केतुं यस्ते देववरुणगा यत्र छन्दाः पाशः तन्त एतेनावगजे यस्ते देववरुणतृष्टुप्छन्दाः पाशः तन्त एतेनावगजे यस्ते देववरुणजगति छन्दाः पाशः तन्त एतेनावगजे सोमो वा एतस्य राज्यमादत्ते
यो राजा सन्द्राज्यो वासो मे न गजते देवसुवामेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुंसवाः त एवास्मै सवान् प्रगच्छन्ति तकेनं पुनः सुवन्ते राज्याय देवसू राजा भवति उदस्थाद्देव्यजितिर्विश्वरूपी आयुर्यज्ञपतावधात् इन्द्राय कृण्वती भागं मित्रागवरुणाग च इयं वा अग्निहोत्री इयं वा एतस्य निषीदति यस्याः अग्निहोत्री निषीदति तामुत्थापयेत् उदस्थाद्देव्यजितिरिति इयं वै देव्यजितिः इमामेवास्मा उत्थापयति आयुर्यज्ञपतावधादित्याः आयुरेवास्मिन् दधाति इन्द्राय कृण्वति भागं मित्रागवरुणागचेत्याह यथा यजुरेवैतत् अवर्तिं वा एषैतस्य पाप्मानं प्रतिज्ञागनिषीदति यस्याग्निहोत्र्युपसृष्टाधिषीदति तान् दुग्ध्वा ब्राह्मणागदद्यात् यस्यान्नन्नाद्यात् अवर्तिमेवास्मिन् पाप्मानं प्रतिमुञ्चति दुग्ध्वा ददाति न ह्यदृष्टा दक्षिणा धीयते पृथिवीं वा एतस्य पयः प्रविशति यस्याग्निहोत्रं दुह्यमानग्रस्कन्दति यदद्यदुग्धं पृथिवीमसक्ता यदोषधीरप्यसरद्यदापः पयो गृहेषु पयो अग्नियासु पयो वत्सेषु पयो अस्तु तन्मयीत्याह पय एवात्मन् गृहेषु पशुषु धत्ते अप उपसृजति अद्भिरेवैनदाप्नोति यो वै यज्ञस्यार्तेनानार्तगुं सगुं सृजति उभे वैतेत ह्यार्च्छतः आर्च्छति खलु वा एतदग्निहोत्रं यद्दुह्यमानग्रस्कन्दति यदभिदुह्यात् आर्तेनानार्तं यज्ञस्य सगुं सृजेत् तदेव गादृक्कीदृक्षहोतव्यम् अथान्यान् दुग्धा पुनरुहोतव्यम् अनार्तेनैवार्तं यज्ञस्य निष्करोति यद्युद्धृतस्य स्कन्देत् यत्ततो हुत्वा पुनरेगात् यज्ञं विच्छिन्द्यात् यत्र स्कन्देत् तन्निषद्य पुनर्गृह्णीयात् यत्रैव स्कन्दति तत एवैनत्पुनर्गृह्णाति तदेव गादृक्कीदृक्षहोतव्यम् अथान्यान् दुग्धा पुनरुहोतव्यम् अनार्तेनैवार्तं यज्ञस्य निष्करोति विवा एतस्य यज्ञश्छिद्यते यस्याग्निहोत्रेऽधिश्रितेष्वान्तरा धावति रुद्रः खलु वा एषः यदग्निः यद्गामन्वत्या वर्तयेत् रुद्रागपशूनपि दध्यात् अपशुर्यजमानः स्यात् यदपोहोन्वति शिञ्चेत् अनाद्यमग्नेरापः अनाद्यपाभ्यामपि दध्यात् गार्हपत्याद्भस्मादागाम् इदं विष्णुर्विचक्रमगति वैष्णव्यर्चाहवनीयात्भगुंसगन्नुद्रवेत् यज्ञो वै विष्णुः यज्ञेनैव यज्ञगुं सन्तनोति भस्मनापदमपि वपति शान्त्यै निवा एतस्याहवनीयो गार्हपत्यं कामयते निगार्हपत्य आहवनीयम् यस्याग्निमनुद्धृतकुं सूर्योऽभिनिम्रोचति दर्भेण हिरण्यं प्रबध्य पुरस्ताद्धरेत् अथाग्निहोत्रं यद्धिरण्यं पुरस्ताद्धरति ज्योतिर्वै हिरण्यं ज्योतिरेवैनं पश्यन्नुद्धरति यदग्निं पूर्वगुं हरत्यथाग्निहोत्रं भागधेगेनैवैनं प्रणयति ब्राह्मण आरुषेग उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति अग्निहोत्रमुपसाद्यातमितो रासीत व्रतमेव हतमनुं मृगते अन्तं वा एष आत्मनो गच्छति यस्तां यति अन्तमेष यज्ञस्य गच्छति यस्याग्निमनुद्धृतकुं सूर्योऽभिनिम्रोचति पुनस्तमन्यजुहोति अन्ते नैवान्तं यज्ञस्य निष्करोति वरुणो वा एतस्य यज्ञं गृह्णाति यस्याग्निमनुद्धृतकुं सूर्योऽभिनिम्रोचति वारुणं चरुं निर्वपेत् तेनैव यज्ञं निष्क्रीणीते
निवा एतस्याह वनीयोगार्हपत्यं कामयते निगार्हपत्य आहवनीयम् यस्याग्निमनुद्धृतकुं सूर्योऽभ्युदेति चतुर्गृहीतमाज्यं पुरस्ताद्धरेत् अथाग्निहोत्रं यदाज्यं पुरस्ताद्धरति एतद्वा अग्नेः प्रियन्धाम यदाज्यं प्रियेणैवैनन्धां न समर्थयति यदग्निं पूर्वगुं हरत्यथाग्निहोत्रं भागधेयेनैवैनं प्रणयति ब्राह्मण आरुषेग उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति पराचीवा एतस्मै व्युच्छति यस्याग्निमनुद्धृतकुं सूर्योऽभ्युदेति उषाः केतुना जुषताम् यज्ञं देवेभिरिन्वितं देवेभ्यो मधुमत्तमग्गस्वाहेति प्रत्यङ्निषद्याज्येन जुहुयात् प्रतीचीमेवास्मै विवासयति अग्निहोत्रमुपसाद्यातमितोरासीत व्रतमेव हतमनुं मृगते अन्तं वा एष आत्मनो गच्छति यस्तां यति अन्तमेष यज्ञस्य गच्छति यस्याग्निमनुद्धृतकुं सूर्योऽभ्युदेति पुनः समन्यजुहोति अन्ते नैवान्तं यज्ञस्य निष्करोति मित्रो वा एतस्य यज्ञं गृह्णाति यस्याग्निमनुद्धृतकुं सूर्योऽभ्युदेति मैत्रं शरुं निर्वपेत् तेनैव यज्ञं निष्क्रीणीते यस्याह वनीगेनुद्वाते गार्हपत्य उद्वागेत् यदाह वनीगमनुद्वाप्यगार्हपत्यं मन्थेत् विच्छिन्द्यात् भ्रातृव्यमस्मै जनयेत् यद्वै यज्ञस्य वास्तव्यं क्रियते तदनु रुद्रोपचरति यत्पूर्वमन्वपश्येत् वास्तव्यमग्निमुपासीत रुद्रोश्च पशून् घातुकः स्यात् आहवनीगमुद्वाप्य गार्हपत्यं बन्धेत् इतः प्रथमं जज्ञे अग्निः स्वाद्योडेरधिजातवेदाः सगागत्रिगातृष्टुभा जगत्या देवेभ्यो हव्यं वहतु प्रजानन्निति छन्दोभिरेवैरग्गस्वाद्योनेः प्रचडयति गार्हपत्यं मन्थति गार्हपत्यं वा अन्वाहिताग्नेः पशव उपतिष्ठन्ते सिगदुद्वागति तदनु पशवोपक्रामन्ति यशैरैरैरमस्व सहसेद्युम्नाय ऊर्जे पत्यायेत्याह पशवो वैरगिः पशूनेवास्मै रमयति सारस्वतौ त्वोत्सौ सविन्धातामित्याह ऋक्सामे वै सारस्वतावुत्सौ ऋक्सामाभ्यामेवैरगुं सविन्धे सम्राडसि विराडसीत्याह रसन्तरं वै सम्राट् बृहद्विराट् ताभ्यामेवैरगुं सविन्धे वज्रो वै चक्रं वज्रो वा एतस्य यज्ञं विच्छिनत्ति यस्यानो भारतो वान्तराग्नीयाति आहवनीगमुद्वाप्य गार्हपत्यादुद्धरेत् यदग्ने पूर्वं प्रभृतं पदगुंहिते सूर्यस्य रश्मीनन्वाततान तत्र रयिष्ठापनुसंभरयितं सन्नसृजसुभत्या वाचभत्येति पूर्वे नैवास्य यज्ञेन यज्ञमनुसन्तनोति त्वमग्ने सप्रथा असीत्याह अग्निः सर्वा देवताः देवताभिरेव यज्ञकुं सन्तनोति अग्न्यके पथि कृते पुरोणाशमष्टाकपालं निर्वपेत् अग्निमेव पथि कृतग्गस्वेन भागधेगेनोपधावति स एवैनं यज्ञिकं पन्थामपि नयति अनड्वान् दक्षिणा वहीह्येष समृद्ध्यै यस्य प्रातः सवने सोमोऽतिरिच्यते माध्यन्तिरगुं सवनं कामयपानोऽभ्यतिरिच्यते गौर्धगति मरुतामिति धगद्वतेषु कुर्वन्ति हिनस्ति वै सन्ध्यधीतं सन्धीव खलु वा एतत् यत्सवनस्यातिरिच्यते यद्धगद्वतेषु कुर्वन्ति सन्धेः शान्त्यै गायत्रकुं सामभवति पञ्चदशस्तोमः तेनैव प्रातः सवनान्नयन्ति मरुत्वतेषु कुर्वन्ति तेनैव बाध्यन्ति नात्सवनान्नगन्ति होतश्च पसमनोन्नगन्ते होतानुशकुंसति मध्यत एव यज्ञकुं समादधाति
यस्य पाध्यन्दिने सवने सोमोऽतिरिच्यते आदित्यं तृतीयसवनं कामगपानोऽभ्यतिरिच्यते गौरिवीतकं सामभवति अतिरिक्तं वै गौरिवीतम् अतिरिक्तं यत्सवनस्यातिरिच्यते अतिरिक्तस्य शान्त्यै मन्महाकुम्मसि सूर्येति कुर्वन्ति यश्चैवादित्यस्य सवनस्य कामेनातिरिच्यते तेनैवैनं कामेन समर्थयन्ति गौरिवीतकुं सामभवति तेनैव माध्यन्दिनात्सवनां नगन्ति सप्तदशस्तोमः तेनैव तृतीयसवनान्नगन्ति होतश्च वसवनोन्नगन्ते होतानुषगुंसति मध्यत एव यज्ञकुं सपादधाति यस्य तृतीयसवने सोमोऽतिरिच्येत उक्थ्यं कुर्वीत यस्योक्थ्येतिरिच्येत अतिरात्रं कुर्वीत यस्यातिरात्रेतिरिच्यते तत्त्वै दुष्प्रज्ञानं यजपानं वा एतत्पशव आसाह्यघन्ति बृहत्सामभवति बृहद्वा इमान् लोकान् दाधार बार्हताः पशवः बृहतैवास्मै पशून् दाधार शिपिविष्टवतीषु कुर्वन्ति शिपिविष्टो वै देवानां पुष्टं पुष्ट्ये वै नकुं सवर्धयन्ति होतश्च वसवनोन्नगन्ते होतानुषगुंसति मध्यत एव यज्ञकुं सपादधाति एकैको वै जनतायामिन्द्रः एकं वा एताविन्द्रमभिसकुं सुनुतः यौ द्वौ सकुं सुनुतः प्रजापतिर्वा एष वितायते यद्यज्ञः तस्य ग्रावाणोदन्ताः अन्यतरं वा एते सकुं सुन्मतोर्निर्बप्स्यति पूर्वेणोपसृत्या देवता इत्याहुः पूर्वोपसृतस्य वै श्रेयान् भवति येति वन्त्याज्यानि भवन्त्यभिजित्यै मरुत्वतीः प्रतिपदः मरुतो वै देवानामपराजितभागतनम् देवानामेवापराजित आगतने गतते उभे बृहद्रथं तरे भवतः इयं वावरथन्तरम् असौ बृहते आभ्यामेवैनमन्तरेति वाचश्च मनसश्च प्राणाच्च पानाच्च दिवश्च पृथिव्याश्च सर्वस्माद्वित्ताद्वेद्यात् अभिवर्तो ब्रह्मसामं भवति सुवर्गस्य लोकस्याभिवृत्यै अभिजित् भवति सुवर्गस्य लोकस्याभिजित्यै विश्वजित् भवति विश्वस्य जित्यै यस्य भूयागुंसो यज्ञक्रतव इत्याहुः स देवता वृन्दयति यद्यज्ञिष्टोमः सोमः परस्तात् स्यात् उक्थ्यं कुर्वीत यद्युक्थ्यः स्यात् अतिरात्रं कुर्वीत यज्ञक्रतुभिरेवास्य देवता वृङ्क्ते यो वै छन्दोभिरभिभवति स सकुं सुन्वतोरभिभवति संवेशागत्वोपवेशागत्वेत्याह छन्दागुंसि वै संवेश उपवेशः छन्दोभिरेवास्ति छन्दागस्यभिभवति इष्टर्गो वा ऋत्विजामध्वर्युः इष्टर्गः खलु वै पूर्वोर्ष्टुः क्षीयते प्राणापानो मृत्योर्मापातमित्याह प्राणापानगोरेव श्रियते प्राणापानो मामाहासिष्टमित्याह नैनं पुराकुशः प्राणापानो जहितः आर्तिं वा एते नियन्ति येषां दीक्षितानां प्रमीयते तङ्गतववर्जेयुः क्रूरकृतामिवैषान् लोकस्यात् आहरदहेति ब्रूजात् तन्दक्षिणतो वेद्यै निधाय सर्पराज्ञिकारिग्भिस्तुयुः इयं वै सर्पतो राज्ञी अस्या एवैनं परिदधति व्यर्थन्तदित्याहुः यत्स्तुतमननुषस्तमिति होता प्रथमः प्राचीना वीतिमार्जालीयं परीयात् यावीरडुब्रुवन् सर्पराज्ञीनां कीर्तयेत् उभगोरेवैनं लोकयोः परिदधति अथो ध्रुवन्त्येवैनम् अथोऽन्येवास्मै ह्नुवते त्रिः पर्यन्ति त्रय इमे लोकाः येभ्य एवैनं लोकेभ्यो ध्रुवते त्रिः पुनः पर्यन्ति षट् सम्पद्यन्ते षड्वा ऋतवः ऋतुभिरेवैनं ध्रुवते अग्न आयुगुंषि पवस इति प्रतिपदं कुर्वीरन् रथं तरसा मैषागुं सोमः स्यात् आयुरेवात्मं दधते
अथो पाप्मानमेव विजहतो यन्ति असुर्यं वा एतस्माद्वर्णं कृत्वा पशवो वीर्यमपक्रामन्ति यस्य यूपो विरोहति त्वाष्ट्रं बहुरूपमालभेत त्वष्टा वै रूपानामीशे य एव रूपाणामीशे सोऽस्मिन् पशून् वीर्यं यच्छति नास्मात् पशवो वीर्यमपक्रामन्ति आर्तिं वा एते निगन्ति येषां दीक्षितानामग्निरुद्वागति यदा हवनीग उद्वागेते यत्तं मन्थेते विच्छिन्द्यात् भ्रातृजमस्मै जनयेते यदा हवनीग उद्वागेते आग्निः ध्रादुद्धरेते यदाग्निः उद्वायेते गार्हपत्यादुद्धरेते यद्गार्हपत्य उद्वायेते अत एव पुनर्मन्थेते अत्र वापसनिलगते यत्र खलु वै निलीनमुत्तमं पश्यन्ति तदेदमिच्छन्ति यस्माद्दारोरुद्वायेते तस्यारणीकुर्यात् कृमुकमपि कुर्यात् एषा वा अग्नेः प्रिया तनूः यत्कृमुकः प्रिययैवैनं तनुवा समर्थयति गार्हपत्यं बन्धति गार्हपत्यो वा अग्नेर्योनिः स्वादेवैनं योनेर्जनयति नास्मै भ्रातृव्यञ्जनयति यस्य सोम उपदस्येते सुवर्णगुं हिरण्यन्वेधा विच्छिद्य ऋजीषेण्यदा धूनुयात् जुहुयादन्यते सोममेवाभिषुणोति सोमं जुहोति सोमस्य वा अभिषूयमानस्य प्रगातनूरुदग्रामते तत्सुवर्णगुं हिरण्यमभवते यत्सुवर्णगुं हिरण्यं कुर्वन्ति प्रिययैवैनं तनुवा समर्थयन्ति यस्याक्रीतगुं सोममपहरेयुः क्रीडीया देवा सैव ततः प्रायश्चित्तिः यस्य क्रीडमपहरेयुः आदारागिश्च फाल्गुनानि चाभिषुनयात् गायत्री जगुं सोममाहरते तस्य योगुंशुः परापतते त आधारा अभवन् इन्द्रो वृत्रमहन् तस्य वल्कः परापतत् तानि फाल्गुनान्यभवन् पशवो वै फाल्गुनानि पशवः सोमो राजा यदा दारागिश्च फाल्गुनानि चाभिषुणोति सोममेव राजारमभिषुणोति श्रुतेन प्रातस्तवने श्रीणीयात् दध्ना मध्यन्दिने नीतमिश्रेण तृतीयसवने अग्निष्टोमः सोमस्याद्रतन्तरसामा य एवर्त्युजो वृता स्युः त एनं याजयेयुः एकाङ्गान् दक्षिणान् दद्यात्तेभ्य एव पुनः स्तोमं क्रीणीयात् यज्ञेनैव तद्यज्ञमिच्छति सैव ततः प्रागश्चित्तिः सर्वाभ्यो वा एष देवताभ्यः सर्वे हेभ्यः पृष्ठेभ्य आत्मानमागुरते यः सत्रायागुरते एतावान् खलु वै पुरुषः यावदस्य वित्तं सर्ववेदसेन गजेत सर्वपृष्ठोऽस्य सोमस्यात् सर्वाभ्य एव देवताभ्यः सर्वे एभ्यः पृष्ठेभ्य आत्मानं निष्क्रीणीते पवपानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवते पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतुगुं वृणु यत्ते पवित्रवर्चिषि अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तस्तथमाद्येषु वयग्गस्यामपतयो रहीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः द्यावा पृथिवीपकसापयोभिः ऋतावरी यज्ञिगे मा पुनीतां बृहद्भिस्तविदस्त्रिभिः वरिशिष्ठैर्देववन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति
ऋषिभिस्तं भृतगुं रसं सर्वगुं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिस्तं भृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकं पावमानी स्वस्ति गणीः सुदुघाहिपगस्पतिः ऋषिभिस्तं भृतो रसः ब्राह्मणेष्वमृतगुम्भितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्तु नीति सह मा पुनातु सोमस्वस्त्या वरुणस्तमीच्या यमो राजा प्रभृणाभिः पुनातु मा जातवेदामोर्जगन्त्या पुनातु प्रजा वै सत्रमासततपस्तप्यपाना अजुह्वतीः देवा अपश्यञ्च वसङ्घृतस्य पूर्णग्स्वधां तमुपोदतिष्ठन्तमजुहवुः तेनार्धमास ऊर्जमवारुन्धत तस्मादर्धमासे देवा युज्यन्ते पितरो पश्यञ्च वसङ्घृतस्य पूर्णग्स्वधां तमुपोदतिष्ठन्तमजुहवुः तेन वास्यूर्जमवारुन्धत तस्मान्मासि पितृभ्यः क्रियते मनुष्या अपश्यञ्च वसङ्घृतस्य पूर्णग्स्वधां तमुपोदतिष्ठन्तमजुहवुः तेन द्वगीमूर्जमवारुन्धत तस्माद्विरह्नो मनुष्येभ्य उपक्रियते प्रातश्च सागञ्च पशवो पश्यञ्च वसङ्घृतस्य पूर्णग्स्वधां तमुपोदतिष्ठन्तमजुहवुः तेन त्रगीमूर्जमवारुन्धत तस्मात् त्रिरह्नः पशवः प्रेरते प्रातः सङ्गवे सायम् असुरा अपश्यञ्च वसङ्घृतस्य पूर्णग्स्वधां तमुपोदतिष्ठन्तमजुहवुः तेन संवत्सर ऊर्जमवारुन्धत ते देवा अमन्यन्त अमीवा इदमभूवन् यद्वयग्स्म इति तगेतानि चातुर्मास्यान्यपश्यन् तानि निरवपन् तैरेवैशान्तामूर्जमवृञ्जत ततो देवा अभवन् परासुराः यद्यजते यापेव देवा ऊर्जमपारुन्धत तां तेनावरुन्धे यत्पितृभ्यः करोति यामेव पितर ऊर्जमपारुन्धत तां तेनावरुन्धे यदा वसथेन्न गुंहरन्ति यामेव मनुष्या ऊर्जमपारुन्धत तां तेनावरुन्धे यद्दक्षिणां ददाति यामेव पशव ऊर्जमपारुन्धत तां तेनावरुन्धे यच्चातुर्मास्यैर्यजते यामेवासुरा ऊर्जमपारुन्धत तां तेनावरुन्धे भवत्यात्मना पराहास्य भ्रातृव्यो भवति विराजो वा एषा विक्रान्तिः यच्चातुर्मास्यानि वैश्वदेवेनास्मिन् लोके प्रत्यतिष्ठते वरुणप्रकाशैरन्तरिक्षे साकमेधैरमुष्मिन् लोके एष हत्वा वै तत्सर्वं भवति य एवं विद्वागश्चातुर्मास्यैर्यजते अग्निर्वापसंवत्सरः आदित्यः परिवत्सरः चन्द्रमा इदावत्सरः वायुरनुवत्सरः यद्वैश्वदेवेन गजते अग्निमेव तत्संवत्सरमाप्नोति तस्माद्वैश्वदेवेन गजमानः संवत्सरेणागस्वस्तिमाशास्तगित्याशासीत यद्वरुणप्रकाशैर्गजते आदित्यमेव तत्परिवत्सरमाप्नोति तस्माद्वरुणप्रकाशैर्गजमानः परिवत्सरेणागस्वस्तिमाशास्तगित्याशासीत यच्छाकमेधैर्गजते चन्द्रमसमेव तदितावत्सरमाप्नोति तस्माच्छाकमेधैर्गजमानः इदावत्सरेणागस्वस्तिमाशास्तगित्याशासीत यत्पितृयज्ञेन गजते देवानेव तदन्ववस्यति अथवा अस्य वागश्चानुवत्सरश्चाप्रीतावुच्छिष्येते यच्छुनासीरीगेन गजते वायुमेव तदनुवत्सरमाप्नोति तस्माच्छुनासीरीगेन गजमानः अनुवत्सरेणागस्वस्तिमाशास्तगित्याशासीत संवत्सरं वा एष ईप्सतीत्याहुः यश्चातुर्मास्यैर्गजत इति एष हत्वै संवत्सरमाप्नोति
य एवं विद्वागश्चातुर्मास्यैर्यजते विश्वे देवास्तमगजन्त तेऽग्निमेवागजन्त तकेतल्लोकमजगन् यस्मिन्नग्निः यद्वैश्वदेवेन गजते एतमेव लोकं जगति यस्मिन्नग्निः अग्नेरेव सागुज्यमुपैति यदा वैश्वदेवेन गजते अथ संवत्सरस्य गृहपतिमाप्नोति यदा संवत्सरस्य गृहपतिमाप्नोति अथ सहस्रगाजिनमाप्नोति यदा सहस्रगाजिनमाप्नोति अथ गृहमेधिनमाप्नोति यदा गृहमेधिनमाप्नोति अथाग्निर्भवति यदाग्निर्भवति अथ गौर्भवति एषा वै वैश्वदेवस्य मात्रा एतद्वा एतेषामवमम् अतो वा उत्तराणि श्रेयागुंसि भवन्ति यद्विश्वे देवास्तमगजन्त तद्वैश्वदेवस्य वैश्वदेवत्वम् अथादित्यो वरुणगुं राजानं वरुणप्रकाशैरगजत सकेतं लोकमजगते यस्मिन्नादित्यः यद्वरुणप्रकाशैर्गजते एतमेव लोकं जगति यस्मिन्नादित्यः आदित्यश्चैव सागुज्यमुपैति यदादित्यो वरुणगुं राजानं वरुणप्रकाशैरगजत तद्वरुणप्रकाशानां वरुणप्रकाशत्वम् अथ सोमो राजा छन्दागुंसि साकमेधैरगजत सकेतं लोकमजगते यस्मिग्श्चन्द्रमा विभाति यत्साकमेधैर्गजते एतमेव लोकं जगति यस्मिग्श्चन्द्रमा विभाति चन्द्रमस एव सागुज्यमुपैति सोमो वै चन्द्रमाः एष हत्वै साक्षात् सोमं भक्षयति य एवं विद्वान् साकमेधैर्गजते यत्सोमश्च राजा छन्दागुंसि च समेधन्त तत्साकमेधानागुं साकमेधत्वम् अथर्तवः पितरः प्रजापतिं पितरं पितृयज्ञेनागजन्त तकेतं लोकमजगन् यस्मिन् ऋतवः यत्पितृयज्ञेन गजते एतमेव लोकं जगति यस्मिन् ऋतवः ऋतूनामेव सागुज्यमुपैति यदृतवः पितरः प्रजापतिं पितरं पितृयज्ञेनागजन्त तत्पितृयज्ञस्य पितृयज्ञत्वम् अथौषधग इमं देवं त्र्यम्बकैरगजन्त प्रथेमहीति ततो वै ता अप्रथन्त य एवं विद्वागस्त्र्यम्बकैर्गजते प्रथते प्रजगा पशुभिः अथ वायुः परमेष्ठिनगुं शुनासीरीगेणागजत स एतं लोकमजगते यस्मिन् वायुः यच्छुनासीरीगेण गजते एतमेव लोकं जगति यस्मिन् वायुः वायोरेव सागुज्यमुपैति ब्रह्मवादिनो वदन्ति प्रचातुर्मास्य गाजीबीयता न प्रमीयता इति जीवन्वा एष ऋतूनप्ययति यदि वसन्ता प्रमीयते वसन्तो भवति यदि ग्रीष्मे ग्रीष्मः यदि वर्षासु वर्षाः यदि शरदि शरत् यदि हेमन् हेमन्तः ऋतुर्भूत्वा संवत्सरमप्ययति संवत्सरः प्रजापतिः प्रजापतिर्वा वैशः हरिः ॐ चतुर्थः प्रश्नः समाप्तः।